व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति मुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति मुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य पंचमाध्यायस्य तृतीयपादस्य व्याख्यानं चलति। अद्य वत्सोक्षाश्वर्षभेभ्यश्च तनुत्वे किञ्यत्तदो निर्धारणे द्वयोरेकस्य डतरच् वा बहूनां जातिपरिप्रश्ने डतमच् एकाच्च प्राचाम् इत्येतेषां सूत्राणां व्याख्यानं भवति। पूर्वं सूत्रं वर्तते वत्सोक्षाश्वर्षभेभ्यश्च तनुत्वे। एतस्य विषये सूत्रतात्पर्यं विचारयन् अत्र काशिकाकारः कथयति यत् पूर्वसूत्रात् ह्रस्वे इत्यस्मात् ह्रस्वे इत्यस्य अत्र अनुवर्तनं न भवति। यतो ह्रस्वे सूत्रं ह्रस्व विशिष्टे अर्थे वर्तमानात् प्रातिपदिकात् यथा विहितं प्रत्ययः भवति इति कथयति। तेन अत्र ह्रस्वत्व हेतुका या संज्ञा तस्यां गम्यमानायामेव तत्र एते प्रत्ययाः भवन्ति येन संज्ञा विषये वंशकः वेणुकः दण्डकः इत्येव रूपेण एते शब्दाः कथिताः वर्तन्ते। एवमेव अत्र सामान्येन यथा पूर्वदिने कुटि शमि शुण्डाभ्योरः इति सूत्रेण कुटि शब्दाः शमि शब्दाः शुण्डा शब्दाः तत्र र प्रत्ययस्य विधानं जातं। तत्रापि एते वेदाः ह्रस्वार्थे द्वैते अत्र र प्रत्ययः विहितः भवति। तेन ह्रस्वः कुटि कुटीरः ह्रस्वः शमि शमीरः ह्रस्वः शुण्डा शुण्डारः एव रूपेण तस्य अर्थः भवति। तो अत्र वत्सोक्षाश्वर्षभेभ्यश्च तनुत्वे इति सूत्रे अत्र ह्रस्वः इति निवृत्तं वर्तते, अर्थात् तस्य सम्बन्धः अत्र न भवति। तेन वत्स उक्षन् अश्व ऋषभ इत्येतेभ्यः सर्वशब्देभ्यः अत्र तनुत्वे द्वैत्ये यत्र तनुत्वं यत्र द्वैत्वं भवति तत्र ष्टरच् प्रत्ययः भवति। अर्थात् यस्य गुणस्य भावात् द्रव्ये शब्दनिवेशः तस्य तनुत्वे प्रत्ययः भवति। यथा अत्र प्रयोगः वर्तते वत्सतरः। वत्सतरः इत्यस्य ह्रस्वः वत्सः वत्सतरः इति प्रयोगः नास्ति अत्र। अर्थात् तनुः वत्सः इति वत्सतरः, तनुः उक्षः इति उक्षतरः, तनुः अश्व इति अश्वतरः, तनुः ऋषभः इति ऋषभतरः एव रूपेण तन्वर्थे अत्र भवति। अतएव अत्र वत्स उक्ष उक्षन् अश्व ऋषभ इत्येदेव शब्दः तनुत्वे द्वैत्ये यदा तनुत्वं द्योत्यं भवति तदा ष्टरच् प्रत्ययः ष्टरच् इत्यत्र तर इति भवति। अत्र शित्वं यद् वर्तते तत् गीप् करणाय वर्तते। षड्गौरादिभ्यः इति सूत्रेण अत्र गीष् भवति। एवं रूपेण एतः स्वरूपः भवति। वत्स इत्युक्ते प्रथमवयः वत्सः। तो प्रथमवयः अर्थात् यः तत्र प्रथमवयसि वर्तमानं भवति तस्मिन् विषये अत्र वर्तते। प्रथमवयः वत्सः तस्य तनुत्वं द्वितीयवयसः प्राप्तिः। तनुत्वम् इत्युक्ते अत्र
द्वितीय वयसः प्राप्तिः भवति। अतः वत्सतरः अर्थात तत्र वत्सायाः किंचित तत्र ऊर्ध्वं वर्तते इति तात्पर्यो भवति। तो अतः अत्र तस्य तनुत्वम् अर्थात द्वितीय वयसः प्राप्तिः। अत्र एवं रूपेण अत्र वत्सतरः यदा तत्र कश्चन पौगण्डावस्थां प्राप्तवान् शिशुवावस्थाम् अतिक्रम्य एवं रूपेण एवं तरुणः उक्षा तस्य तनुत्वं तृतीय वयसः प्राप्तिः। एवमेव अश्वेन अश्वायाम् उत्पन्नः अश्वः अश्वेन अश्वायाम् उत्पन्नः अश्वः भवति। तस्य तनुत्वम् अन्यपितृकता वर्तते। एवं तत्र तनुत्व विषये सर्वस्य भिन्नता वर्तते। वत्सस्य तनुत्वे द्वितीय वयसः प्राप्तिः। उक्षा इत्यस्य तरुणः उक्षा तत्र भवति, तस्य तनुत्वं तृतीयान्वयः प्राप्तिः, तृतीय वयः प्राप्तिः। अश्वेन अश्वायाम् उत्पन्नः अश्वः तस्य तनुत्वं भवति अन्यपितृगता, तस्य अन्यः पिता भवेत्। एवं अनड्वान् ऋषभः इत्युक्ते तस्य तनुत्वं भारोद्वहने मन्दशक्तिता, भारोद्वहने तस्य शक्तिः मन्दा स्यात्, अतीव तीव्र न भवति इति कृत्वा एतेषां समेषां तनुत्व विषये भिन्नता वर्तते। एकमेव तनुत्वं सर्वत्र नास्ति। यथा अत्र प्रतिपादितं वत्सस्य तनुत्वं भवति द्वितीया वयसः प्राप्तिः। एवमेव उक्ष्णः तत्र तनुत्वं भवति तृतीयावस्था प्राप्तिः। एवं अश्वस्य अश्वायाम् उत्पन्नः तस्य तनुत्वं भवति अन्यपितृकत्वम्। एवं अत्र ऋषभितस्य अनुड्वान् ऋषभः कथ्यते अर्थात् वृषभः तस्य तनुत्वं भवति वारोद्वहने मन्दशक्तिता, अर्थात् मन्दशक्तिता इत्युक्ते अल्पसामर्थ्यम्। अल्पसामर्थ्यम् इति वदति तत्र न्यूनसामर्थ्यम् इति वक्तुं शक्यते मन्दशक्तिता इत्यस्य। तो एवं रूपेण एतस्य सूत्रस्य विषये काशिकाग्रन्थे विचारः वर्तते। भाष्यकारः अत्र किं कथयति तावत् भाष्यविषये पश्यामः। भाष्यकारः अत्र पूर्वं वार्तिककारस्य एकं वार्तिकं प्रस्तौति। वत्सादिभ्यः तनुत्वे कार्ष्ये प्रतिषेधः। वत्सादिभ्यः तनुत्वे प्रत्ययः भवति। वत्सादिभ्यः इत्युक्ते वत्सशब्दात्, उक्षशब्दात्, अश्वशब्दात्, ऋषभशब्दात् एतेभ्यः तनुत्वे अत्र तत्र प्रत्ययः भवति। अत्र प्रश्नः भवति यत् तनुत्वे इत्यस्य तनुत्वम् इत्यस्य किं तात्पर्यं? तनुत्व इत्यस्य कार्श्यं भवति कृशता, कार्श्यं नाम कृशता। तो कृशता विषये अत्र प्रत्ययः भवति वा? भाष्यकारः कथयति, तत्र वार्तिककारः कथयति वत्सादिभ्यः तनुत्वे कार्श्ये प्रतिषेधः। वत्सादिभ्यः तनुत्वे कार्श्ये प्रतिषेधः भवति, अर्थात् कृशत्वं तत्र नोपलक्ष्यते तनुत्वेन। अयं कृशः वत्सः इत्युक्ते वत्सतरः इति न वक्तुं शक्यते इत्यर्थः। अतः कृशः वत्सः वत्सरः इति भवति। कृशः वत्सः वत्सरः इति मा भूत्, वत्सतरः इति मा भूत् इत्युक्ते वत्सरः नहीं वत्सतरः इति। कृशः वत्सः वत्सतरः इति न भवेत् इति कृत्वा अत्र कार्श्ये प्रतिषेधः इति कथनीयम्। कारणं किमस्ति? तनुत्ते इति सामान्येन उपादानात् तत्र कृशे वत्सेपि वत्सतरः इति प्रयोगः भवितुमर्हति। तन्न भवेत् इति कृत्वा अत्र एतत् वार्तिकं करणीयं, तस्य निषेधः करणीयः। प्रश्नः भवति स तर्हि प्रतिषेधः वक्तव्यः वा न वा वक्तव्यः? प्रतिषेधे वक्तव्ये तत्र भिन्नतया सूत्रं करणीयम्, अथवा पदादिकं दातव्यं भवति। अर्थात् वत्सोरुक्षार्षभेभ्यश्च तत्र तनुत्वे आकार्षे तनुत्वे, आकार्षे तनुत्वे अर्थात् कार्षे तनुत्वे न भवति इति वक्तव्यं स्यात्। भाष्यकारः कथयति एतस्य कथनस्य आवश्यकता एव नास्ति। तर्हि कथं तस्य ज्ञानं स्यात्?
तस्य ध्यानं स्यात्, तस्य विषये विचारः स्यात्, कथम् एतत्सर्वं भवितुमर्हति। भाष्यकारः कथयति यस्य गुणस्य हि भावात् द्रव्ये शब्दनिवेशः तदभिधाने तस्मिन् गुणे वक्तव्ये प्रत्ययेन भवितव्यम्। अर्थात यस्य गुणस्य हि भावात्, यह गुणः यस्मिन् द्रव्य विशेषे तिष्ठति तस्य तत्र सत्वात् द्रव्ये यह शब्द निवेशः क्रियते तदभिधाने, तस्य अर्थस्य अभिधाने, अर्थ विचारे तस्मिन् गुणे वक्तव्ये, तस्मिन् यह गुणः तत्र तिष्ठति तस्मिन् गुणे वक्तव्ये प्रत्ययेन भवितव्य। अर्थात प्रत्ययः एव तदर्थं कथयति। न च कार्षस्य भावात् द्रव्ये वत्स शब्दः, कार्षस्य सत्त्वे द्रव्ये वत्स शब्दस्य प्रयोगः न भवति। अतः तद्विषये भी तद्विषयकतनुत्वेऽपि विचारः न भविष्यति इत्यर्थः इति तात्पर्यं वर्तते। अतएव अत्र उच्यते न च कार्षस्य भावात् द्रव्ये वत्स शब्दनिवेशः चेत् कार्षे सति वत्स शब्दस्य निवेशः स्यात् तर्हि तद्बोधनाय अत्र तत्र डतरच् प्रत्ययः स्यात्, तत् किन्तु तथा नास्ति। अतः अत्र न भवति। अत्र ष्टरच् इति प्रत्ययः भवति। क्षम्यताम्, ष्टरच् प्रत्ययस्य यतोहि इतः पूर्वं यत् सूत्रं वर्तते कासु गोणिभ्यां ष्टरच्, तो अष्टरच् इति प्रत्ययस्य अत्र अर्वृत्तिः भवति। तेन अष्टरच् इति प्रत्ययः भवति। वत्सतरः, उक्षतरः, अश्वतरः, ऋषभतरः एवं रूपेण तत्र प्रत्ययः विधीयते। कस्य प्रत्ययः? ष्टरच् प्रत्ययः। यद्यपि तस्मिन् सूत्रे तस्य प्रत्ययस्य कथनं नास्ति, तथापि कासु गोणिभ्याम् अष्टरच् सूत्रात् ष्टरच् इत्यस्य अत्र अनुवृत्तिर्भवति इति ध्येयम्। तो एवं अत्र वत्स शब्दात्, उक्ष शब्दात्, अश्व शब्दात्, ऋषभ शब्दात् अत्र अष्टरच् प्रत्ययः भवति तनुत्वे, परन्तु प्रत्येकं तनुत्वं भिन्नं भिन्नं वर्तते। यस्य तनुत्व विषये चर्चा अत्र काशिकाकारेण विहिता। यदि भाषे एतादृशी तत्र चिन्ता न कृता वर्तते, किन्तु काशिकाकारेण अत्र तनुत्वं भिन्नं भिन्नं प्रतिपादितं। तेन वत्स विषये द्वितीय वयसः प्राप्तिः तनुत्वं भवति, एवं उक्ष विषये तृतीय वयसः प्राप्तिः भवति। अश्व विषये अन्य पितृकत्व रूपा तत्र तनुत्वं तनुता वर्तते। एवं ऋषभ विषये भारोद्वहने मंदशक्तित्वम् अत्र तनुत्वं वर्तते। इतोऽयं भिन्नं भिन्नं तनुत्वं सर्वत्र राजते इति अत्र तत्र काशिकाकारेण यथा प्रतिपादितं। भाष्यकारः केवलं तत्र तनु विषये, तत्र तनुत्व विषये अत्र किं कारणं करणीयम्, अथ च कार्षार्थे तस्य प्रवृत्तिर्भवति न वा भवति इति विषये विचारः सञ्जातः। अधुना सूत्रद्वय विषये विचारः प्रवर्तते। एकं सूत्रं वर्तते किं यत् तदो निर्धारणे द्वयोरेकस्य डतरच्। अपरं सूत्रं वर्तते वा बहूनां जाति परिप्रश्ने डतमच्। अर्थात यदा द्वयोः एकस्य निर्धारणं तत्र किं शब्दात्, यत् शब्दात्, तत् शब्दात्, तदा तत्र डतरच् प्रत्ययः भवति। यदा बहूनां जाति परिप्रश्ने विषये निर्धारणं भवति तदा डतमच् प्रत्ययः भवति। एवं रूपेण अनयोः सूत्रयोः अर्थः अत्र विहितः वर्तते। किन्तु वयं काशिका दृष्ट्या पूर्वं विचारं कुर्मः। काशिकाकारः अत्र कया रीत्या एते सूत्र तत्र व्याख्याति, पूर्वं तत्र किं यत् तदो निर्धारणे द्वयोरेकस्य डतरच् इति विषये पश्यामः। काशिकाग्रन्थं किं यत् तत् इत्येतेभ्यः प्रातिपदिकेभ्यः यदा द्वयोः एकस्य निर्धारणं भवति तदा तस्मात् प्रातिपदिकात् किम् इत्यस्मात्, यत् इत्यस्मात्, तत् इत्यस्मात् वा अत्र डतरच् प्रत्ययः भवति। अत्र अयमपि प्रत्ययः यथा पूर्वम् उक्तमासीत् स्वार्थे भवति, किन्तु केभ्यः भवति? निर्धार्यमाणवाचिभ्यः। निर्धार्यमाणवाचकाः ये शब्दाः सन्ति, प्रातिपदिकानि सन्ति, तेभ्यः अत्र प्रत्ययः भवति। तत्र निर्धारणं कया रीत्या भवति? तो जात्या क्रियया गुणेन संज्ञया वा
समुदायात् एकदेशस्य पृथक्करणं यद्भवति तन्निर्धारणं कथ्यते। जात्या निर्धारणं भवेत्, क्रियया निर्धारणं भवेत्, गुणेन वा निर्धारणं भवेत्, संज्ञया वा निर्धारणं भवेत् समुदायात् कस्यचित् एकस्य, तदा पृथक्करणं तन्निर्धारणं कथ्यते। यथा अत्र कतरः भवतोः कठः, अत्र किं शब्दः वर्तते, किमिति शब्दः यः वर्तते तत्र प्रश्न अत्र निर्धारे विषयः वर्तते। कठि इति शाखा वर्तते, कृष्णयजुर्वेदस्य कठि इति शाखा वर्तते। कठि इति कलाप इति एवं एताः शाखाः वर्तन्ते वेदस्य। तत्र भवतोः कः कठः, कतरः कठः, कः कठः इति प्रयोगः वर्तते सामान्येन। भवतोः कः कठः अर्थात् कठ शाखाध्यायी कः वर्तते। तो अत्र कः इत्युक्ते अत्र किम शब्दात् अत्र डतरच प्रत्ययः जातः। कियतदोः निर्धारणे द्वयोरेकस्य डतरच, डतरच प्रत्यय सति अत्र किं भवति, डतरच इत्यस्य डकारस्य इत्संज्ञा भवति, चकारस्य केवलम् अतर इति अवशिष्यते। डित्वात् किम घटकस्य इम इति टेः लोपः भवति, तेन ककारः अतर इत्यत्र अकारे तस्य मिलितं भवति, तेन स्वरूपं भवति तस्य कतरत् इति, कतरः इति। तो कतरः भवतोः कठः, अत्र किं शब्दात् एव डतरस् प्रत्ययः कतरः इति भवति। एवं कतरो भवतोः कारकः, कतरो भवतोः कारकः अत्रापि तथैव वर्तते। तो अत्र पूर्वम् अत्र क्रियया पूर्वं तत्र संज्ञा निर्धारणं जातं। कतरः भवतोः कठः, कठः जातित्वेन वा वक्तुं शक्यते। अत्र कठ जातीयः कः वर्तते भवतोः। अनन्तरं तत्र क्रियया कतरो भवतोः कारकः, अत्र कारकः कः वर्तते भवतोः। एवं कतरः भवतोः पटुः, गुणेन, गुणेन अत्र निर्धारणं वर्तते। भवतोः कतरः पटुः भवति। एवमेव तत्र संज्ञया कतरः भवतोः देवदत्तः, अर्थात उभयोः तत्र अत्र निर्धारणं कथं भवेत् इति अतएव अत्र निर्धारणं भवति। कतरोः भवतोः पटुः, एवं कतरो भवतो देवदत्तः, तथा संज्ञा निर्धारणं, कतरो भवतोः देवदत्तः इति निर्धारणम्। एवं सर्वस्य निर्धारणे संजाते अत्र यतरो भव, अत्र एवं तत्र यत शब्दात् तथैव एते प्रत्ययाः दर्शिताः सन्ति। यतरो भवतोः कारकः, यतरो भवतोः पटुः, यतरो भवतोः देवदत्तः। एवं ततरः आगच्छतु तत्शब्दात्, तत्शब्दात् एवं रूपेण अत्र समेषाम् उदाहरणम् अत्र प्रदर्शितम् काशिकाकारेण। महाविभाषया अत्र प्रत्ययः विकल्पते। महाविभाषा अर्थात समर्थानां प्रथमात् वा इति यत् मया महाविभाषा वर्तते, अतः पत्रो अत्र प्रत्ययः विकल्पते, विकल्पेन प्रत्ययः भवति। तेन कः भवतो देवदत्तः सः आगच्छति एवं रूपेण अपि प्रयोगः भवति। निर्धारणे इत्यत्र या सप्तमी विभक्ति वर्तते, सा सप्तमी विभक्ति तत्र निर्धारणे एकस्य वा इति च बहुनाम इति निर्धारणे वा, तो एवं एतेषु अर्थेषु विषये अत्र दृश्यते। निर्धारणे इति विषय सप्तमी निर्देशः द्वयोः इति समुदायात् निर्धारण विभक्तिः एकस्य इति निर्धार्यमाणे निर्देशः। एकस्य इति यत् वर्तते द्वयोः एकस्य द्वयोः एकस्य निर्धारणे डतमच भवति। तो एवं अत्र एकस्य इति अर्थ निर्धारणं वर्तते, निर्धार्यमाणस्य निर्देशात्। एवं एतस्य सूत्रस्य विषये विचारः भगवता काशिकाकरणे विहितः। अत्र च कयटोपि स्वीयं मतं तत्र दर्शयति। तो एवं
एतत्सूत्रस्य विषये विचारः भवति तथैव वा बहूनां जाति परिप्रश्ने डत्मच् इति सूत्रविषये विचारः। अत्र काशिकाकारः कथयति यत् किं शब्दात् यत् शब्दात् तत् शब्दात् यतो हि किं यत् तदो इति सूत्रात् तत् किं यत् तदः इति सम्पूर्णम् अनुवर्तते। अत्रापि निर्धारणे इत्यस्यापि सम्बन्धः एकस्य इत्यस्यापि सम्बन्धः। एवं बहूनाम् अत्र मध्ये एकस्य निर्धारणे गम्यमाने जाति परिप्रश्न विषयेभ्यः एकस्य अवशेषः भवति, अर्थात् एकः एव तिष्ठति। तो एवं रूपेण निर्धारण विषये अत्र उच्यते। अतः अत्र बहूनाम् इति निर्धारणे षष्ठी इत्यपि अयमपि बोधितवान्। बहूनां मध्ये एकस्य निर्धारणे गम्यमाने जाति परिप्रश्न विषयेभ्यः जाति परिप्रश्न विषयेभ्यः अत्र किं यत् तद् इत्येतेभ्यः अत्र विकल्पेन डतमच् प्रत्ययः भवति। तेन कतमः भवतां कठः यतमः भवतां कठः ततमः आगच्छतु एते प्रयोगाः दर्शिताः वर्तन्ते। अस्तु तावत् अग्रेपि अत्र विचारयति काशिकाकारः यत् वा वचनम् अकजर्थम्। अत्र वा इति वचनं वर्तते। वा बहूनां जाति प्रश्ने डत्मच्, अर्थात् वैकल्पिकी प्रवृत्ति भवति अत्र डत्मच् प्रत्ययस्य। तर्हि पक्षे किं विधेयं स्यात्? उच्यते वा वचनम् अकजर्थम्, अकच् प्रत्यय विधानार्थं वर्तते। यकः भवतां कठः सकः आगच्छतु। महाविभाषा च प्रत्यय विकल्पार्थानुवर्तते एव। को भवतां कठः यो भवतां कठः सः आगच्छति एव रूपेण अत्र प्रयासः भवति। जाति परिप्रश्न इति किम्? जाति विषये परिप्रश्नो कथं वर्तते? तदा उच्यते एतद् विषये यत् महाविभाषा च प्रत्यय विकल्पार्था अनुवर्तते एव। को भवतां कठः यो भवतां कठः सः आगच्छति। अर्थात् अत्र वैकल्पिकसत्त्वात् एकदा न कश्चन प्रत्ययः भवति। तेन कः भवतां कठः यो भवतां कठः सः आगच्छति एवं रूपेण तत्र भवति। जाति परिप्रश्ने इत्युक्ते जाति विषयकः एव परिप्रश्नः यदा भवति, यदा च संज्ञा विषयकः प्रश्नः भवति तत्र प्रयोगः न भवति इत्यर्थः। अतः डत्मच् प्रत्ययः तत्र भवति। यदा अत्र उक्तं जाति परिप्रश्न इति किं? को भवतां देवदत्तः। अत्र संज्ञा विषये तत्र संज्ञाम् आदाय अत्र निर्धारणं पृष्टः भवति। परिप्रश्न ग्रहणं च किमः एव विशेषणं। परिप्रश्न ग्रहणं यद् वर्तते केवलं किमः विशेषणं वर्तते, सर्वस्य विशेषणं नास्ति। कथं न भवति? यत् तदो असम्भवात्। यतो किं शब्देन ही प्रश्नः भवति, यत् शब्देन तत् शब्देन वा प्रश्नः न भवति। अतः असम्भवात् तस्य सम्बन्धः न जायते। जातिग्रहणं तु सर्वैः सम्बध्यते। जातिग्रहणस्य सर्वत्र सम्बन्धः वर्तते। किमः अस्मिन् विषये डतरमपि इच्छन्ति केचित्, अर्थात् किं शब्दात् डतर प्रत्ययः अपि केचन वाञ्छन्ति। एवं किम कतरः भवतां कठः कतरः भवतां कलापः कतर कतमौ एवं रूपेण अत्र जाति परिप्रश्न विषये अत्र एते कथितौ वर्तन्ते। अग्रे तावत् वार्तिकं तत्र एतस्य विषये एतत्सूत्रद्वय विषये अत्र भाष्यकारः किं कथयति पूर्वं विचारयामः। अग्रे पुनः तत्र अन्यत् विषये विचारः भवति। अत्र भाष्यकारः पूर्वं वार्तिकं प्रस्तौति किमादीनां द्विबहुवर्थे प्रत्ययविधानात् उपाध्यानर्थक्यम्। किमादीनां द्विबहुवर्थे, द्वर्थे अत्र डतरच् प्रत्ययस्य, बहुवर्थे अत्र डतमच् प्रत्ययस्य विधानस्य सत्त्वात् अत्र उपाध्यानर्थक्यम्, उपाधि ग्रहणस्य अनर्थकं भवति। किमादीनां द्विबहुवर्थे प्रत्ययविधानात् उपाधि ग्रहणं तत्र अनर्थकं भवति। अतः उपाधि विषये अत्र चिन्तनं न जायते इति कथनमस्ति पूर्वं तत्र वार्तिककारस्य।
एतद् विषये भाष्यकारः कथयति किमादीनां द्विबहुवर्थे प्रत्ययविधानात् उपाधिग्रहणम् अनर्थकं न भवति। उपाधिग्रहणं कर्तुं शक्यते। अत्र किं कारणं कियत् किमादीनां द्विबहुवर्थे प्रत्ययविधानम् उपाधिग्रहणम् अनर्थकं भवति। उच्यते वही धारणं निर्धारणम्। अत्र निर्धारण शब्दस्य अर्थं प्रस्तौति बहिः धारणं निर्धारणम्। तो बहिः धारणं निर्धारणम् इत्युच्यते तत् कदा भवति? यावता द्वयोः एकस्य बहिः धारणं भवति। द्वयोः एकस्य बहिः धारणं भवति तदा निर्धारणं कथ्यते। अत्र उपाध्यनर्थक्यम् इति यद् यद् वाक्यम् अत्र वर्तते तस्मिन् विषये अत्र कैयटः कथयति द्वयोः इत्यनर्थकम्। द्वयोः इत्यस्य ग्रहणं न करणीयम्। बहुनामपि निर्धारणे डतरच् इष्टत्वात्। केवलं द्वयोः निर्धारणे एव डतरच् प्रत्ययः न भवति। बहुनाम निर्धारणेपि डतरच् प्रत्ययः दृश्यते। कुत्र दृश्यते? अजाति परिप्रश्नेपि कथम शब्द दर्शनात्। अजाति परिप्रश्ने कथम शब्दस्य तत्र प्रयोगः दृश्यते। वा बहुनाम इत्यत्र जाति परिप्रश्न ग्रहणं न कर्तव्यं भवति। अथवा द्वयोः इत्यस्य निर्धारण षष्ठ्यन्तत्वात् एकस्य इति न वक्तव्यं भवति। अर्थात द्वयोः इत्यत्र निर्धारण षष्ठ्यन्तत्वात् अत्र एकस्य इति तत्र वक्तव्यं न भवति इति अत्र कथितवान् कैयटः। किन्तु एतद् विषये यद् वार्तिके किमादीनां द्विबहुवर्थे प्रत्ययविधानाद् उपाध्यानर्थक्यम् इत्याह वार्तिककारः तस्मिन् विषये नागेशः कथयति वार्तिके द्विबहुवर्थे इत्युपलक्षणम् इति तात्पर्यम्। अत्र उपलक्षणं भवति। अर्थात् द्वयोः बहुनां च मध्ये निर्धारण विषयीभूतार्थे प्रत्ययस्य विधानं भवति इत्यर्थः। तत्र द्वयोः इत्यस्य वैयर्थपरतया भाष्य व्याख्याने किं कारणम्? अतएव तत्र बहिः धारणम् इत्युक्तं वर्तते। तो बहिः धारणम् इत्यादि भाष्या संगतिः स्यात् यदा तत्र तादृशार्थः न क्रियेत। नहि तेन ग्रन्थेन द्वयोः इत्यस्य प्रत्याख्यानं लभ्यते। किन्तु एक ग्रहणस्य इति कश्चन पृच्छति ननु इत्यादिना तदा एतस्य विषये अत्र नागेशः कथयति तस्य भाष्य पाठस्य असंप्रदायिकत्वम् इत्याशेनैव व्याख्यानात्। अर्थात् तथा भूतः यः पाठः वर्तते सः सांप्रदायिकः नास्ति। अर्थात् सिद्धान्तसम्मतः नास्ति इत्युक्ता अत्र अथवेत्यादिना उक्तम्। किन्तु एतद् विषये नागेशः कथयति अयं विचारः चिन्तनीयः वर्तते। प्रत्ययसूत्रस्य भाष्य विरोधः प्रत्ययसूत्रे यद् भाष्यं वर्तते तत्र विरोधः भवति। कथमिति? प्रकृतवार्तिके द्ववर्थे प्रत्ययविधानं भवति इति हेतुपादानस्य असंगत्यापत्तेश्च अतः एतन्न वक्तव्यं भवति इति अत्र समाहितवान्। अग्रे तावत् कथयति अपर आह बहूनां जाति परिप्रश्ने डतमच प्रत्ययः इत्यत्र बहुग्रहणम् अनर्थकं वर्तते। बहुग्रहणं न कर बहूनां जाति परिप्रश्ने डतमच इत्यत्र बहुग्रहणम् अनर्थकं भवति इति कश्चन वदति। प्रश्नः भवति किं कारणम् अनर्थकं भवति बहूनाम् इत्यत्र बहुग्रहणम्? उच्यते किमित्येतत् परिप्रश्ने वर्तते। अर्थात किम शब्दः यः अत्र प्रयुक्तः वर्तते सः केवलं परिप्रश्ने वर्तते। परिप्रश्नश्च कदा भवति? अनिर्ज्ञाते अर्थे भवति। परिप्रश्नः यदा यत्र कुत्रापि परिप्रश्नः भवति अनिर्ज्ञाते अर्थे, ज्ञाते अर्थे न भवति। अनिर्ज्ञातं च बहुषु स्वयमेव जायते। तो द्वयोः द्वेकयोः पुनः निर्ज्ञातं भवति, अनिर्ज्ञातं न भवति। द्वयोः द्वेकयोः अर्थात् द्वित्वम् एकत्वं च प्रायः निर्ज्ञातं भवति। निर्ज्ञातत्वात् द्वेकयोः परिप्रश्नः न भवति। अतः परिप्रश्नाभावात्
किमेव नास्ति, यदा किमः इत्यस्य स्थितिरेव नास्ति तर्हि प्रत्ययस्य विधानं कथं स्यात्? तो एवं रीत्या अत्र किम तत्र एतस्य विषये अत्र बहुनां ग्रहणम् इत्यस्य अनर्थकं मत्वा अत्र भाष्यकारः बहुनाम् इत्यस्य ग्रहणम् अत्र प्रत्याख्याति। परिप्रश्नाभावात् किमेव नास्ति कुतः प्रत्ययः इति। अतः किमिति शब्दस्य बहुनां भवति तु अत्र बहुनां प्रयोगेपि किं विषये स्वतः एव तत्र बहुत्वं स्यात्, पृथक्तया बहुग्रहणस्य आवश्यकता नास्ति इति भाष्यकारः प्रतिपादयति। एतस्य व्याख्यानमपि करोति कैयटः, कथयति डतमचः उत्सर्गस्य द्वयोः एकस्य निर्धारणे डतरचः अपवादस्य विधानात् बहुनाम् एव निर्धारणे डतमच प्रत्ययः भविष्यति। किं कारणं किमेतत् इत्यादि इह अग्रन्थः, अतः तत्र ग्रन्थः किं कारणं किमेतत् एवं तत्र कश्चन ग्रन्थः नास्ति। किमः परिमाणे डति च इत्यत्यः एव अयं ग्रन्थः इति कश्चन वदति। न हि इह संख्याग्रहणमस्ति येन अस्य ग्रन्थस्य उपयोगः स्यात्। अत्र संख्याग्रहणं नास्ति, अतः एतस्य ग्रन्थस्य उपयोगः न वर्तते। अत्यन्तासम्बद्धश्च इह अयं ग्रन्थः। अयं ग्रन्थः कीदृशः वर्तते? अत्यन्तासम्बद्धः, तस्य सम्बन्धः नास्ति। यतोहि पूर्वापरिभावरूपेण सम्बन्धः अत्र अपेक्षणीयः भवति, अतः अत्र सम्बन्धः तादृशः नास्ति। किमः? यतोहि अतएव अत्र उच्यते यत् किं कारणं किमेतत् इत्यादि इह ग्रन्थः न वर्तते। किमा संख्या प्रमाण डति च इत्यत्र एव अयं ग्रन्थः कथनीयः। अत्र संख्याग्रहणे इह संख्याग्रहणं नास्ति येन अस्य ग्रन्थस्य उपयोगः स्यात्। अत्यन्त सम्बन्धश्च इह अयं ग्रन्थः। एकद्विविषयस्यापि प्रश्नस्य सम्भवात्। एक विषयेपि द्विविषयेपि प्रश्नः भवितुमर्हति। को भवान्, कतरो भवान्, कठः इत्येव रूपेण। इत्थम् अत्र अत्र प्रश्नः भवति, तर्हि वा बहुनां जाति प्रश्ने डत्मच् इत्यत्र यः बहुनाम् इति प्रयोगः भाष्यकारेण प्रत्याख्यातः, किं सः पूर्णतया प्रत्याख्यातः भवति अथवा तस्य प्रयोजनं कथञ्चित् वर्तते। तो एवं तत्र द्रष्टव्यं भवति यत् ज्ञात विषयेपि अर्थ विषये शब्द प्रयोगं विदधाति सूत्रकारः। कथमिति? तर्हि स्पष्टतया प्रतिबोधनाय। तो यद्यपि किं शब्दस्य प्रयोगः सर्वत्र बहुत्वे भवति, अतः अत्र बहुनाम् इति कथनस्य आवश्यकता नास्ति, तथापि शीघ्र बोधोपपादनाय, यतोहि तत्र किं शब्देन बहुत्वस्य अभिसन्धानं यद् भवति तत्र चिन्तनेन व्याख्यानेन भवितुमर्हेत्। किन्तु बहुनाम् इति शब्दस्य प्रयोगः चेत् सूत्रे एव स्यात्, तर्हि आयासं विनैव तस्य अर्थस्य लाभः भवति इति कृत्वा तस्य शीघ्रतया अर्थप्रतिपादनाय सः बहुनाम् इति शब्दः तत्र चरितार्थः भवति इति वक्तुं शक्यते। किन्तु विचारावस्थायां किं शब्देन तस्यापि तत्र स्वयमेव बहुत्वस्य सिद्धत्वात् तदर्थ प्रतिप्रयोगः भवति, किन्तु अनुसन्धानं तु आवश्यकं भवत्येव। तो अनुसन्धानं विनैव केवलं सूत्रमाध्यमेनैव तत्र बोधः स्यात् इति कृत्वा बहुनाम् इति ग्रहणं कथञ्चित् वक्तुं शक्यते, एवं प्रतिपादितं वर्तते। अग्रे तावत् सूत्रमस्ति एकाच्च प्राचाम्। एकाच्च प्राचाम् इति सूत्रविषये काशिकाकारः कथयति, एक शब्दात् प्राचाम् आचार्याणां मतेनापि अत्र डतरच डतमच इत्येतौ प्रत्ययो भवतः। कस्मिन् विषये? स्वस्मिन् विषये। अत्र चकारः यः वर्तते एकाच्च प्राचाम् इत्यत्र, चकारः अत्र डतरच इत्यस्य अनुकर्षणार्थः वर्तते। यतोहि इतः प्राक् केवलं डतमच प्रत्ययः, डतरच प्रत्ययः तत्र दूरे वर्तते, तचकारेण तस्य अनुकर्षणं भवति इति कृत्वा द्वयोः प्रत्यययोः अत्र विधानं भवति।
तो द्वयोः निर्धारणे डतरच बहुनाम ड्रतमच प्रश्न भवति। तो अत्र जाति पर प्रश्न इति नानुवर्तते। सामान्येन विधानम् एक तरह भवतोः देवदत्ता। अत्र द्वयोः एकस्य निर्धारणे अत्र एक शब्दात् भवतोः अयम् एकः इति अर्थ जिज्ञासायाम् अत्र एक शब्दात् डतरच प्रत्ययः तेन भवतोः एक तरह देवदत्तः इति प्रयोगः भवति। एवं एकतमः यदा बहवः जनाः तत्र भवतां कश्चन एकः देवदत्तः इत्युक्ते एकतमः देवदत्तः इति भवति। तो एवं एतस्य विचारः भवति। प्राचाम् इति ग्रहणं किमर्थं वर्तते? यतो हि प्रायः आचार्याणां ग्रहणं यद् भवति सूत्रे तद् विकल्पबोधनाय वर्तते। अत्र वैकल्पिकी व्यवस्था स्वयमेव वर्तते, वाइत्यस्य ग्रहणम् अनुवर्तते अत्र, अतः स्वयमेव वैकल्पिकत्वं वर्तते। पुनः प्राचाम् इति ग्रहणं किमर्थं वर्तते? तदा उच्यते अत्र प्राचां ग्रहणं पूजार्थम् अर्थात् सम्मानार्थम् अर्थात् प्राचीनाः अपि एवं स्वीकुर्वन्ति इति तेषां स्वरूपं बोधनाय तेषां तत्र सम्मान प्रदर्शनाय अत्र प्राचाम् इति ग्रहणं कृतं वर्तते। तो एवं काशिकाकारः एकाच प्राचाम् इति सूत्रम् अत्र व्याख्याति। एतस्मिन् विषये भाष्यकारस्य कः आशयः तावत् वयं तर्कयामः। अत्र प्राचाम् इति वचनं किमर्थम् इत्येव प्रश्नः भवति भाष्ये पूर्वं। प्राग्वचनं किमर्थम्? उत्तरं भवति विभाषा यथा स्यात्। विकल्पेन कार्यं भवेत् अर्थात् एक शब्दात् विकल्पेन डतो प्रत्ययो भवतः एतदर्थम् अत्र प्राचाम् इति कथनं वर्तते मदत् प्रदर्शनाय इति वक्तुं शक्यते। अत्र वार्तिककारः कथयति प्राग्वचनानर्थक्यं च विभाषा प्रकरणम्। यतो हि अत्र एतत् प्रकरणं विभाषा प्रकरणं वर्तते। अत्र विभाषायाः अनुवृत्तिर्भवति सर्वत्र, अतः अत्र प्राग्वचनं विभाषा यथा स्यात् एतदर्थं वर्तते। एवं अत्र सूचितं प्राग्वचनम् अनर्थं किं कारणं? विभाषा प्रकरणात् प्रकृता महाविभाषा तथैव सिद्धम्, अतः एतत् न करणीयम्। इदरूपेण अत्र प्राचाम् इत्यस्य व्याख्यानं कृतवान् अर्थात् प्राचाम् इत्यस्य प्रत्याख्यानं कृतवान् भाष्यकारेण। किन्तु एतस्य प्रयोजनं काशिकाकारेण दर्शितवान् यत् पूजार्थं मंगल वर्तते। तो अत्र पूजार्थम् इति कथं न कृतं भगवता भाष्यकारेण? केवलं प्रत्याख्यानमेव कथं कृतं? तस्य एवं कारणं यत् साम्प्रतं तस्य तद्रूपेण प्रयोगाभावात् समान प्रकटनमेव अवशिष्यते इति कृत्वा तस्य किमपि तत्र साधुत्व विषये प्रयोजनं नास्ति इति कृत्वा अत्र विभाषा प्रकरणं प्राग्वचनम् अनर्थकम् इत्युक्तवान् भाष्यकारः। किन्तु तत् सम्मान प्रदर्शनाय अर्थात् प्राचीनाः अपि एवं स्वीकुर्वन्ति इति सूचनाय च अत्र प्राचां ग्रहणं कथञ्चित् सार्थकं वक्तुं शक्यते। तो एवं एतानि सूत्राणि भाष्यदृष्ट्या काशिकादृष्ट्या अस्माभिः तत्र विचारितानि सन्ति। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।